नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे अद्य 40+200तमे पाठे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे ऊर्णुय आच्छादने इति धातोः रूपसाधनिका प्रसंगे लिटि लकारे नन्द्राः संयोगादयः इति सूत्रं व्याख्याय एतत् सूत्रादनन्तरं या पंक्तिः नु शब्दस्य द्वित्वम् अणत्वस्य असिद्धत्वात् पूर्वत्रासिद्धीयमद्विर्वचने इति त्वनित्यम् उभौ साभ्यासस्येति लिंगात् इयं पंक्तिः वैषद्येन व्याख्याता। मन्ये भवद्भिः सर्वैरपि अवगता भवेत्। तदनन्तरं लिटि लकारे उभयोरपि पदयोः धातोः अस्य सर्वाण्यपि रूपाणि निगदितानि। ततः अग्रे अद्य लुट् लकारम् आरभ्य शेषेषु लकारेषु ऊर्णुधातोः रूपाणि उच्यन्ते। तत्र लुटि लकारे तासिः प्रत्ययो भवति। धातुः अयम् अनेकाच्त्वात् सेट् वर्तते। तासेः इडागमो भवति। अतः इडादिः प्रत्ययः अस्ति ईतास्। इडादौ प्रत्यये परे विभाषोर्णोः इति सूत्रेण इडादि प्रत्ययस्य विकल्पेन ङिद्वद् भावो विहितः। ङिद्वद् भाव पक्षे किङिति च इति गुणनिषेधो भवति। अतः धातोः उकारस्य उवङीकृते रूपाणि सिद्ध्यन्ति। ङित्वा भाव पक्षे धातोः उकारस्य सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणो भवति। उकारस्य ओकारः, ओकारस्य अचिपरे अवादेशो भवति। एवं च उभयोरपि पदयोः द्विविधं रूपं भवति। ङित्वपक्षे एकं, ङित्वा भावपक्षे च द्वितीयं। परस्मैपदे अपि आत्मनेपदे अपि। एवं च चतुर्विधानि रूपाणि भवन्ति। अवगतं? लुटि लकारे चतुर्विधानि रूपाणि भवन्ति। तत्र प्रथमं परस्मैपदे ङित्वपक्षे गुणाभावे उवङीकृते रूपाणि उच्यन्ते। ऊर्णुविता, ऊर्णुवितारौ, ऊर्णुवितारः, ऊर्णुवितासि, ऊर्णुवितास्थः, ऊर्णुवितास्थ, ऊर्णुवितास्मि, ऊर्णुवितास्वः, ऊर्णुवितास्मः। ङित्वा भाव पक्षे उकारस्य गुणे ओकारे अवादेशे ऊर्णविता, ऊर्णवितारौ, ऊर्णवितारः, ऊर्णवितासि, ऊर्णवितास्थः, ऊर्णवितास्थ, ऊर्णवितास्मि, ऊर्णवितास्वः, ऊर्णवितास्मः। एतानि रूपाणि परस्मैपदे उक्तानि। तथैव द्विविधानि रूपाणि आत्मनेपदेपि भवन्ति। तत्र ङित्वपक्षे गुणाभावे उवङादेशे रूपाणि भवन्ति। ऊर्णुविता, ऊर्णुवितारौ, ऊर्णुवितारः, ऊर्णुवितासे, ऊर्णुवितासाथे, ऊर्णुविताध्वे, ऊर्णुविताहे, ऊर्णुवितास्वहे, ऊर्णुवितास्महे। ङित्वा भाव पक्षे गुणे ऊर्णविता, ऊर्णवितारौ, ऊर्णवितारः, ऊर्णवितासे, ऊर्णवितासाथे, ऊर्णविताध्वे, ऊर्णविताहे, ऊर्णवितास्महे, ऊर्णवितास्महे। एवमेव लिटि अपि चतुर्विधानि रूपाणि भवन्ति।
परस्मैपदे द्विविधानि आत्मनेपदे च द्विविधानि। प्रथमं परस्मैपदे ङित्वपक्षे ऊर्णुविष्यति ऊर्णुविष्यतः ऊर्णुविष्यन्ति ऊर्णुविष्यसि ऊर्णुविष्यथः ऊर्णुविष्यथ ऊर्णुविष्यामि ऊर्णुविष्यावः ऊर्णुविष्यामः। ङित्वा भाव पक्षे गुणे ऊर्णविष्यति ऊर्णविष्यतः ऊर्णविष्यन्ति ऊर्णविष्यसि ऊर्णविष्यथः ऊर्णविष्यथ ऊर्णविष्यामि ऊर्णविष्यावः ऊर्णविष्यामः। एवमेव आत्मनेपदे अपि ङित्वपक्षे उभङि ऊर्णुविष्यति ऊर्णुविष्यतः ऊर्णुविष्यन्ति। आत्मनेपदे ऊर्णुविष्यते ऊर्णुविष्येते ऊर्णुविष्यन्ते ऊर्णुविष्यसे ऊर्णुविष्येथे ऊर्णुविष्यन्त्वे ऊर्णुविष्ये ऊर्णुविष्यावहे ऊर्णुविष्यामहे। एवं ङित्वा भाव पक्षे गुणे ऊर्णविष्यते ऊर्णविष्येते ऊर्णविष्यन्ते ऊर्णविष्यसे ऊर्णविष्येथे ऊर्णविष्यध्वे ऊर्णविष्ये ऊर्णविष्यावहे ऊर्णविष्यामहे। एवं लुटि लकारे चतुर्विधानि नृटि लकारे च चतुर्विधानि रूपाणि उक्तानि। अग्रे लोटि लकारे ऊर्णोतेर्विभाषा इति पूर्वोक्तं सूत्रं प्रवर्तते। यथा लटि तद्वत् लोटि अपि विकल्पेन वृद्धिर्भवति वृद्धिभावपक्षे गुणो भवति। इति हलादौ सार्वधातुके तत्र तु तिपि शिपि मिपि च विकल्पेन वृद्धिर्भवति। अत्र लोटि लकारे तिपि परे विकल्पेन वृद्धिर्भवति। शिपि परे तु सेह ह्यादेशे न वृद्धेः नापि गुणस्य प्रसंगः। हेः अपित्वात् अपित्वेन ङित्वात् गुणवृद्ध्योर् निषेधो भवति। उत्तम पुरुषे मिपि तत्र आडागमे हलादित्वा भावात् न भवति वृद्धिः अपितु गुण एव। एवं च लोटि लकारे रूपाणि भवन्ति परस्मैपदे ऊर्णौतु ऊर्णोतु तातंग पक्षे ऊर्णुतात् ऊर्णुताम् ऊर्णुवन्तु। मध्यम पुरुषे ऊर्णुहि ऊर्णुतात् ऊर्णुतम् ऊर्णुता। उत्तम पुरुषे ऊर्णवानि ऊर्णवाव ऊर्णवाम। परस्मैपदे एतानि रूपाणि। आत्मनेपदे ऊर्णुताम् ऊर्णुवाताम् ऊर्णुवताम् ऊर्णुष्व ऊर्णुवाथाम् ऊर्णुध्वम् ऊर्णवै ऊर्णवावहै ऊर्णवामहै। उत्तम पुरुषे आडागमे आटः पित्वात् पित्वेन ङित्वा भावात् गुणो भवति। लोटि रूपाणि उक्तानि। अग्रे लङि लङि ऊर्णोतेर्विभाषा इत्यनेन विकल्पेन वृद्धौ प्राप्तायां तिपि सिपि मिपस्तु अमादेशो भवति। अतः हलादित्वा भावात् तत्र तु प्राप्तिर्नास्ति। तिपि अस्ति सिपि च अस्ति। विकल्पेन वृद्धेः प्राप्तिः ऊर्णोतेर्विभाषा इति सूत्रेण। सा वृद्धिः बाध्यते। वृद्धिं बाधित्वा गुणः विधीयते। तदर्थं सूत्रम् उपन्यस्यते गुणोप्रिक्ते। पदद्वयं वर्तते। गुणः प्रथमैकवचनम् अप्रिक्ते सप्तम्यैकवचनं सप्तम्येकवचनम्। ऊर्णोतेर्विभाषा इति सूत्रात्
ऊर्णोतेः इति पदम् अनुवृत्तम् उतो वृद्धिर्लुकि हलि इति सूत्रात् हलि इति पदम् अनुवृत्तम् नाभ्यस्तस्याचि पिति सार्वधातुके इति सूत्रात् पिति सार्वधातुके इति द्वे पदे अनुवृत्ते एवं च सूत्रस्य अस्य अर्थो भवति ऊर्णोतेर्गुणः स्यात् न तु वृद्धिः। ऊर्णो धातोः वृद्धिं बाधित्वा गुण एव भवति। गुणोपि विकल्पेन प्राप्तः अस्ति। वृद्धि विकल्पेन वृद्धिभाव पक्षे गुणः अपि प्राप्तः अस्ति। पुनः अनेन सूत्रेण गुणविधानस्य फलं किं? वृद्धिबाधः, वृद्धिर्न भवति। ऊर्णोतेर्गुणः स्यात् अर्थात गुण एव स्यात् न तु वृद्धिः। कुत्र? हलादौ पिति सार्वधातुके परे। यह प्रत्ययः हलादिः पित् सार्वधातुक संज्ञकश्च अस्ति। तस्मिन् तादृशाः प्रत्ययाः सन्ति। तिप् सिप् मिपः। तत्र मिपः अमादेशे हलादित्वाभावात् तत्र वृद्धेः प्राप्तिर्नासीत्। तिपि मिपि च हलादित्वात् पित्वात् सार्वधातुकत्वाच्च वृद्धिविकल्पः प्राप्तः आसीत्। सः वृद्धिविकल्पः बाध्यते। अतः गुण एव भवति। तेन द्वे द्वे रूपे न भवतः तिपि सिपि च अपितु एकम एकम एव रूपम। यथा लटि तिपि सिपि मिपि द्वे द्वे रूपे भवतः तथा अत्र न। ऊर्णो धातोः लङि लकारे आडागमे लङः स्थाने प्रथम पुरुषैकवचने परस्मैपदे तिवादेशे शपि शपो लुकि आ ऊर्णु आटश्च इति वृद्धौ और्णु अग्रे ति तेः इकारस्य लोपे तकारस्य अप्रिक्त संज्ञायाम् अप्रिक्ते हलादौ पिति सार्वधातुके इदं सूत्रं प्रवर्तते। अप्रिक्त संज्ञकः हलादिः पित् सार्वधातुकः अस्ति त इति। तस्मिन् परे ऊर्णोतेर्विभाषा इत्यनेन प्राप्तायाः वृद्धेः अनेन सूत्रेण बाधं कृत्वा गुणः एव विहितः। गुणः एव भवति, वृद्धिर्न भवति। प्राप्तायाः वृद्धिर्निषेधे कृते गुणः एव जायते। गुणस्तु सार्वधातुकार्धातुकयोः इति सूत्रेणैव भवितुम् अर्हति। पुनः इदं सूत्रं किमर्थं? गुणं बाधित्वा या वृद्धिः प्राप्ता उतो वृद्धिर्लुकि हलि इत्यनेन नित्यं प्राप्ता तां बाधित्वा ऊर्णोतिर्विभाषा इत्यनेन विकल्पेन प्राप्ता तां वृद्धिं प्रबाध्य गुणमात्रस्य विधानार्थम् इदं सूत्रं कृतम्। अनेन सूत्रेण त इति अप्रिक्त संज्ञके सार्वधातुके हलादौ प्रत्यये परतः उकारस्य गुणः ओकारः भवति। तेन किं रूपं सिद्धम्? औरुणोत् रूपाणि भवन्ति। औरुणोत्, औरुणुताम्, औरुणुवन्, औरुणोः, औरुणुतम्, औरुणुत, औरुणवम्, औरुणुव, औरुणुमा। एतानि रूपाणि लङि लकारे परस्मैपदे सन्ति। एवमेव आत्मनेपदे तत्र तादीनां प्रत्ययानां ङित्वात् गुणो न भवति। सार्वधातुकार्धातुकयोः इति प्राप्तस्य गुणस्य किङिति च इति निषेधो भवति। अजादौ प्रत्यये परतः उवङ् आदेशो भवति। रूपाणि भवन्ति औरुणुत, औरुणुवाताम्, औरुणुवत, औरुणुथाः, औरुणुवाथाम्, औरुणुध्वम्, औरुणुवि, औरुणुवहि, औरुणुमहि। एवं च लङि रूपाणि उक्तानि। अत्र ग्रन्थे अपि कानिचन रूपाणि उक्तानि सन्ति। लुटि लकारे ऊर्णुविता, ऊर्णविता पक्षद्वये अर्थात ङित्वपक्षे ङित्वाभाव पक्षे च रूपद्वयम् उक्तम्।
ऊर्णौतु ऊर्णोत्वु लोटी लकारे वृद्धि विकल्पेन रूपद्वयम् उक्तम् ऊर्णवाणी परस्मैपदे उत्तम पुरुषे आडागमे गुणे रूपम उक्तम ऊर्णवै लोटी लकारे आत्मनेपदे उत्तम पुरुषे आडागमे गुणः भवति गुणोप्रिक्ते इति सूत्रं व्याख्यातमेव सूत्रमिदं किमर्थम् उक्तं वृद्ध्यपवादः अयं विधिः वृद्धेः अपवादः अस्ति रूपं किं त औरुणोत् प्रथम पुरुषैकवचने एकमेव एवमेव औरुणोः मध्यम पुरुषैकवचने अन्यानि रूपाणि स्वयं ऊहनीयानि अस्माभिः निगदितानि अग्रे विधिलिङ्गि लकारे रूपाणि भवन्ति ऊर्णुयात् ऊर्णुयाताम् ऊर्णुयुः ऊर्णुयाः ऊर्णुयातम् ऊर्णुयात ऊर्णुयाम् ऊर्णुयाव ऊर्णुयामान् अत्र याडागम विशिष्टस्य टिपः याडागम विशिष्टस्य च शिपः ङित्वात् यासुट् परस्मैपदेषु दात्तो ङिच्च यासुटः ङित्वं विहितं यासुटः ङित्वेन प्रत्ययः ङित् भवति ङित्वात् पित्वं बाध्यते ङिच्च पिन्न ङित्वं विशेष विहितम् अस्ति यासुडागमस्य तेन ङित्वेन टिप् शिपोः पित्वं बाधितं पित्वस्य बाधात् टिपि शिपि च ऊर्णोतेर्विभाषा इति सूत्रेण विकल्पेन वृद्धिर् न भवति इति ग्रंथे उल्लिखितम् ऊर्णुयात् ऊर्णुयाः इह वृद्धिर्न टिपि शिपि च परे वृद्धिर्न भवति कस्मात् न भवति ङिच्च पिन्न इति भाष्यात् ङिच्च पिन्न पिच्च ङिन्न इति भाष्यं वर्तते विशेष विहितेन ङित्वेन पित्वस्य बाधात् पित्वाभावात् वृद्धिर्न भवति पिति परे वृद्धिर्विहिता अस्ति हलादौ पिति सार्वधातुके रूपाणि सर्वाणि उक्तानि विधिलिङ्गे परस्मैपदे उक्तानि आत्मनेपदे रूपाणि वक्तव्यानि आत्मनेपदे स्युडागमो भवति सकारस्य लिङ्गः सलोपोऽनन्त्यस्य इति लोपो भवति इयः यकारस्य तकारे परे लोपो भवति अचि परे यकारः श्रूयते किंच प्रत्ययानां ङित्वात् धातोः प्राप्तस्य गुणस्य किंच इति निषेधो भवति ईकारे परे उवङ् आदेशो भवति तेन रूपाणि भवन्ति ऊर्णुवीत ऊर्णुवीयाताम् ऊर्णुवीयुः ऊर्णुवीरन् आत्मनेपदे रूपम् उच्यते ऊर्णुवीत ऊर्णुवीयाताम् ऊर्णुवीरन् ऊर्णुवीथाः ऊर्णुवीयाथाम् ऊर्णुवीध्वम् ऊर्णुवीय ऊर्णुवीवहि ऊर्णुवीमहि एवं च विधिलिङ्गि परस्मैपदे अपि आत्मनेपदे अपि रूपाणि उक्तानि अग्रे आशीर्लिङ्गि आशीर्लिङ्गि परस्मैपदे उकारस्य दीर्घो भवति अकृत् सार्वधातुकयोर् दीर्घः रूपाणि भवन्ति ऊर्णुयात् ऊर्णुयास्ताम् ऊर्णुयासुः ऊर्णुयाः ऊर्णुयास्तम् ऊर्णुयास्त ऊर्णुयासम् ऊर्णुयास्व ऊर्णुयास्म ऊर्णुयात् इति एकं रूपम् उल्लिखितं ततः अग्रे आत्मनेपदे आत्मनेपदे स्युडागम विशिष्टस्य प्रत्ययस्य वलादित्वात् आर्धातुकत्वाच्च इडागमो भवति इडागमे प्रत्यय इडादिः प्रत्ययः जायते तो प्रत्ययस्य इडादित्वात् किं भवति विभाषोर्णोः इति सूत्रेण विकल्पेन ङिद्वद् भावो भवति ङिद्वद् भाव पक्षे गुणनिषेधे उवङ् आदेशे रूपं भवति ङित्वा भावे गुणे उकारस्य ओकारे अवादेशे रूपं भवति एवं द्विविधं रूपं भवति आत्मनेपदे प्रथमं ङित्वपक्षे गुणाभावे उवङि ऊर्णुविशिष्ट
ऊरुणुविशीयास्ताम् ऊरुणुविशीरन् ऊरुणुविशिष्ठाः ऊरुणुविशीयास्थाम् ऊरुणुविशीध्वम् ऊरुणुविशीध्वम् ऊरुणुविशीय ऊरुणुविशीवहि ऊरुणुविशीमहि। एतानि रूपाणि ङित्वपक्षे सन्ति। ङित्वाभावपक्षे गुणे कृते रूपाणि भवन्ति ऊर्णविशिष्ट ऊर्णविशीयास्ताम् ऊर्णविशीरन् ऊर्णविशिष्ठाः ऊर्णविशीयास्थाम् ऊर्णविशीध्वम् ऊर्णविशीध्वम् ऊर्णविशीय ऊर्णविशीवहि ऊर्णविशीमहि। तो आशीर्लिंगी त्रिविधानि रूपाणि जातानि। परस्मैपदे एकविधम् आत्मनेपदे च द्विविधम् त्रिविधानि रूपाणि। अग्रे आशीर्लिंगी आत्मनेपदे द्विविधम् अपि रूपम् उक्तम् ऊर्णुविशिष्ट ऊर्णविशिष्ट। अग्रे लुङिलकारे परस्मैपदे तत्र सिचः इडागमो भवति। तो इडादिः प्रत्ययः वर्तते सिच् इस् तस्य विभाषोर्णोः इति ङित्वं विकल्पेन भवति। ङित्वपक्षे गुणवृद्ध्योः निषेधो भवति। अतः उभङ्गादेशे एकविधं रूपं। ङित्वाभावपक्षे किं भवति? ङित्वाभावपक्षे सिचि वृद्धिः परस्मैपदेषु इति सूत्रेण वृद्धिः नित्यं प्राप्ता भवति। तां वृद्धिं नित्यप्राप्तां बाधित्वा अत्र द्वितीयं सूत्रं वर्तते ऊर्णोतेर्विभाषा। एकं पूर्वं गतम् ऊर्णोतेर्विभाषा, इदं द्वितीयम् अस्ति। द्वाभ्यामपि सूत्राभ्यां वृद्धिः विकल्प्यते, परन्तु पूर्वोक्तेन सूत्रेण का वृद्धिः विकल्प्यते? या वृद्धिः उतो वृद्धिर्लुकि हलि इति सूत्रेण प्राप्ता, सा विकल्प्यते। अनेन सूत्रेण का वृद्धिः विकल्प्यते? लुङिलकारे परस्मैपदक परके सिचि परे या वृद्धिः प्राप्ता सिचि वृद्धिः परस्मैपदेषु इत्यनेन सा विकल्प्यते। सूत्रमस्ति ऊर्णोतिर्विभाषा। पदद्वयं वर्तते। अत्र नेटि इति सूत्रात् इति इति पदम् अनुवृत्तं। सिचि वृद्धिः परस्मैपदेषु इति सूत्रम् अनुवृत्तम्। अतः सूत्रस्यास्य अर्थो भवति ऊर्णोतेः इडादौ सिचि परस्मैपदे परे वा वृद्धिः स्यात्। परस्मैपद पर के इडादौ सिचि परे ऊर्णोतेः धातोः वृद्धिः विकल्पेन भवति। तत्र इडादिः सिच् वर्तते, परस्मैपदम् अस्ति। अतः अत्र ऊर्णोतिर्विभाषा इति सूत्रेण वृद्धिः विकल्पेन भवति। वृद्धिपक्षे उकारस्य औकारे आवादेशे रूपाणि भवन्ति। किंच वृद्ध्यभावपक्षे गुणो भवति। सिचि परे सार्वधातुकार्धातुकयोः इति सूत्रेण गुणो भवति। गुणे उकारस्य ओकारे अवादेशे रूपाणि भवन्ति। एवं त्रिविधानि रूपाणि परस्मैपदे भवन्ति। प्रथमं उभङ्पक्षे रूपाणि औरुणुवीत् औरुणुविष्टाम् औरुणुविषुः औरुणुवीः औरुणुविष्टम् औरुणुविष्ट औरुणुविषम् औरुणुविश्व औरुणुविष्मा। एतानि रूपाणि ङित्वपक्षे। ङित्वाभावपक्षे ऊर्णोतेर्विभाषा इति सूत्रेण वृद्धौ वृद्धिपक्षे रूपाणि औरुणावीत् औरुणाविष्टाम् औरुणाविषुः औरुणावीः औरुणाविष्टम् औरुणाविष्ट औरुणाविषम् औरुणाविश्व औरुणाविष्मा। वृद्ध्यभावे गुणपक्षे रूपम् औरुणवीत् औरुणविष्टाम् औरुणविषुः औरुणवीः औरुणविष्टम् औरुणविष्ट औरुणविषम् औरुणविश्व
और नविष्म त्रिविधा निरूपाणी उक्तानि तत्र ग्रंथे लिखितं पक्षे गुणः औरनावीत वृद्धि पक्षे औरनाविष्टां रूपद्वयम् उक्तं औरनाविषु इत्यपि औरनावीत औरनाविष्टां औरनाविषु परस्मैपदे त्रीण्यपि रूपाणि उक्तानि वृद्ध्यभाव पक्षे गुणे औरनवीत औरनविष्टां औरनविषु परस्मै प्रथम पुरुषे त्रीणि रूपाणि उक्तानि अग्रे त्रिविधानि रूपाणि तु परस्मैपदे जातानि औरनुवीत औरनावीत औरनवीत आत्मनेपदे तत्रापि इडादिः प्रत्ययः अस्ति सिच् तस्सिङ्गित्वं भवति विकल्पेन विभाषवर्णो इति सूत्रेण ङित्वपक्षे उभङ्गादेशः ङित्वाभावपक्षे गुणः तद्विविधानि रूपाणि आत्मनेपदे अपि भवन्ति प्रथमं ङित्वपक्षे उभङ्गादेशे औरनुविष्ट औरनुविषाताम् औरनुविशत औरनुविष्ठाः औरनुविशाथाम् औरनुविध्वम् औरनुविध्वम् औरनुविषि औरनुविष्वहि औरनुविष्महि ङित्वाभावे गुणे औरनविष्ट औरनविशाताम् औरनविशत औरनविष्ठाः औरनविशाथाम् औरनविध्वम् औरनविध्वम् औरनविषि औरनविष्वहि औरनविष्महि सर्वाधिकानि रूपाणि अत्र लुङ् एव भवन्ति एवं लृङि चतुर्विधानि रूपाणि द्विविधानि परस्मैपदे द्विविधानि आत्मनेपदे तत्र लृङि लकारे ङित्वपक्षे उभङि रूपाणि भवन्ति औरनुविष्यत् औरनुविष्यताम् औरनुविष्यन् औरनुविष्यः औरनुविष्यतम् औरनुविष्यत औरनुविष्यम् औरनुविष्याव औरनुविष्याम ङित्वाभावे गुणे औरनविष्यत् औरनविष्यताम् औरनविष्यन् औरनविष्यः औरनविष्यतम् औरनविष्यत औरनविष्यम् औरनविष्याव औरनविष्याम एवमेव आत्मनेपदे ङित्वपक्षे औरनुविष्यत औरनुविष्येताम् औरनुविष्यन्त औरनुविष्यथाः औरनुविष्येताम् औरनुविष्यध्वम् औरनुविष्ये औरनुविष्यावहि औरनुविष्यामहि ङित्वाभावे गुणे औरनविष्यत औरनविष्येताम् औरनविष्यन्त औरनविष्यथाः औरनविष्येताम् औरनविष्यध्वम् औरनविष्ये औरनविष्यावहि औरनविष्यामहि एवं च ऊर्णुय धातोः सर्वाणि रूपाणि सर्वेषु लकारेषु निगदितानि अत्रैव भवतु पाठविरामः ओम शान्ति शान्ति शान्तिः।